हर हर शंकर जय जय शंकर हर हर शंकर जय जय शंकर जय जय शंकर हर हर शंकर हर हर शंकर जय जय शंकर नमः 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 अच्युतानंद गोविंदाय उपातदुतक्षकिद्वारा श्री परमेश्वर प्रीत्यर्थं सुवेशोभणे मुहूर्ते शम्भूद्वीपे भरतवर्षे भरतखण्डे उत्तमानव्यावहारिकचान्द्रमाणेन संवत्सरे दक्षिणायने श्रीमन्षाऋतौ श्रावणमासे शुक्लपक्षे अष्टम्यां वासरः सौम्यवासरे शुभनक्षत्रे शुभक्षेत्रे गंगापूजनं करिष्ये। नमामि गंगे तव पादपङ्कजं सुरासुरैर्वन्दित दिव्यरूपं भुक्तिं च मुक्तिं च ददासि नित्यं भावानुसारेण यथा नराणां गंगाम्बायै नमः ध्यायामि गंगाम्बायै नमः आवाहयामि गंगाम्बायै नमः आसनं समर्पयामि गंगाम्बायै नमः पाद्यं समर्पयामि गंगाम्बायै नमः अर्घ्यं समर्पयामि गंगाम्बायै नमः आचमनं समर्पयामि गंगाम्बायै नमः वस्त्रम् silakan kamera. ओम विवस्थासुसनान्यथाभिधेनुसागाः पूजमानाः देवसोमा गंगाम्बायै नमः वस्त्रयुग्मं समर्पयामि गंगाम्बायै नमः हरिद्राकुङ्कुमं समर्पयामि सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोस्तुते गंगाम्बायै नमः हरिद्राकुङ्कुमाक्षतानि समर्पयामि सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोस्तुते गंगाम्बायै नमः हरिद्राकुङ्कुमं समर्पयामि वाटर में ओम सर्वस्य देवस्य पत्ये नमः ओम ईशानस्य देवस्य पत्ये नमः ओम पशुपते देवस्य पत्ये नमः ओम रुद्रस्य देवस्य पत्ये नमः ओम उग्रस्य देवस्य पत्ये नमः ओम भीमस्य देवस्य पत्ये नमः ओम महाराज देवस्य पत्ये नमः गंगाम्बायै नमः नानाविध परिमलपत्र पुष्पाक्षतानि समर्पयामि नमामि गंगे तव पादपङ्कजं सुरासुरैर्वन्दित दिव्यरूपं भुक्तिं च मुक्तिं च ददासि नित्यं भावानुसारेण यथा नराणां गंगाम्बायै नमः पुष्पाञ्जलिं समर्पयामि गंगाम्बायै नमः धूपमाघ्रापयामि गंगाम्बायै नमः साक्षात् सवितृदीपं दर्शयामि धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि नैवेद्यं ओम नमो भगवती अशेष तीर्थालवाले शिवजटाधिरूढे एहि गंगे गंगांबिके नमः स्वाहा गंगाम्बायै नमः पृथूकनिवेदनं समर्पयामि गंगाम्बायै नमः पृथूकनिवेदनं समर्पयामि गंगाम्बायै नमः पृथूकनिवेदनं समर्पयामि ओम वेदाहमेकं पुरुषं महान्तम् आदित्यवर्णं नमस्तुवारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वाभिवदनीयास्ते गंगाम्बायै नमः नीराजनं दर्शयामि नीराजनानन्तरं शुद्धाचमनीयं समर्पयामि नमस्करोमि हर नमः पार्वतीपतये हर हर महादेव हर गंगे हर गंगे हर गंगे गंगाध्यान पुरस्सरं गंगां प्रविश्य गंगा गंगेति योद्रुयाद्योजनानां शतैरपि मुच्यते सर्वपापेभ्यो संसगच्छति
విశ్వేశం మాధవం డిందండపానంచ భైరవం వందే కాశీం గుహాం గంగాం భవానీం మణికండికాం స్నానకాలే పఠే నిత్యం యత్ర యత్ర జలాశయే గంగాసారమాప్నోతి ప్రపఠేనాత్ర సంశయః గంగే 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 గంగే. చెప్పండి. ఇహ జన్మని అందరూ చెప్తారు. జన్మని జన్మాంతర దోష నివారణార్థం బాల్య కౌమార వార్ధక్యేషు సర్వ దోష నివారణార్థం మాతృనింద గురునింద సర్వదోష నివారణార్థం మమ సర్వ దోష నివారణార్థం ఋషికేశు సన్నిధౌ వీరభద్ర క్షేత్రౌ గంగా స్నానం గురుచరణ సన్నిధౌ స్నానం కరిష్యామి. హర గంగే హర గంగే హర గంగే గంగే. సర్వదోష నివారణార్థం మంచి సార్ దగ్గరికి వెళ్తే నలుగురు తెలుసు. లేకుండా సన్యాసం జయ జయ శంకర జయ జయ శంకర హర హర శంకర జయ జయ శంకర హర హర శంకర జయ జయ శంకర హర హర శంకర జయ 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 శంకర హర హర శంకర జయ జయ శంకర హర హర శంకర జయ జయ శంకర హర హర శంకర జయ జయ శంకర జయ జయ శంకర హర హర శంకర హర హర శంకర జయ జయ శంకర జయ జయ శంకర హర హర శంకర హర హర శంకర. ఆంధ్రదేశస్య ప్రత్యేక స్థాయి ప్రాప్త్యర్థం ఆదిత్యాది నవగ్రహ దోష పరిహారార్థం ఆదిత్యాది నవగ్రహ శాంతి హోమాక్షే కర్మ కరిష్యే
आदौ निर्विघ्नेन महागणाधिपति पूजनां करिष्ये ओम गणानां गणपतिर्महामहे कविकरेण वर्षवस्तमं देवराज ब्रह्मणां ब्रह्मणस्पदां श्रीमन्नाथस्य साधनं गंगापतये नमः ध्यायामि गंगापतये नमः आवाहयामि गंगापतये नमः नवरत्न सिंहासनं समर्पयामि गंगापतये नमः पादयोः पाद्यं समर्पयामि गंगापतये नमः हस्तयोः अर्घ्यं समर्पयामि गंगापतये नमः मुखे आचमनीयं समर्पयामि गंगापतये नमः औपचारिक स्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि गंगापतये नमः वस्त्रार्थं पुष्पं समर्पयामि गंगापतये नमः यज्ञोपवीतार्थं पुष्पं समर्पयामि गंगापतये नमः दिव्यश्री चन्दनं समर्पयामि गंगापतये नमः पुष्पाक्षतैः पूजयामि गं सुमुखाय नमः गं एकदन्ताय नमः गं कपिलाय नमः गं गजनन्दाय नमः गं लम्बोदराय नमः गं विकटाय नमः गं विघ्नराजाय नमः गं गणाधिपाय नमः गं धूमकेतवे नमः गं गणाध्यक्षाय नमः गं भालचन्द्राय नमः गं निरायणाय नमः गं सूर्यकुन्दाय नमः गं सूर्यप्रकन्नाय नमः गं हेरम्बाय नमः गं स्कन्दपूर्वजाय नमः गं सर्वसिद्धिप्रदायकाय नमः श्रीमहागणाधिपतये नमः नानाविध परिमलपत्र पुष्पाक्षतान् समर्पयामि गंगणपतये नमः धूपमात्रापयामि गंगणपतये नमः साक्षात् देवं दर्शयामि धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि नैवेद्यम् गंगणपतये नमः मोहशुद्धन्ताम्बूलं समर्पयामि ओम हिरण्यपात्रं पूर्णदावे द्रव्यदानेति एकदा ब्रह्मवादे एकदेव यमानादित्यदादि आनंद कर्पूर मंगल नीराजनं दर्शयामि नीराजनानन्तरं शुद्धाचमनीयं समर्पयामि नमस्करोमि नमः पार्वतीवये हर हर महादेव सुमुखस्तेन दन्तस्य कपिलगणगः लम्बोदरस्य विकटाक्षराजोगणाधिपः धूमकेतुर्गाध्यक्षपादेन्द्रविधानः वक्रतुण्डस्य प्रकण्डाहेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि एप्पडे श्रुयादिति विद्यारम्भे वाहेर्कवेशनिर्गमेध शृङ्गामे सर्वकार्येषु विघ्नस्तस्य निरायते महागणाधिपतये नमः अनेक प्रार्थना नमस्काराञ्जलिं समर्पयामि अनयाय वक्षतिद्यानावाहनाय षोडशोपचार पूजा च भगवान् सर्वात्मकः सर्वं श्री महागणपतये सुप्रीतः सुप्रसन्ना भवतु उत्तरे शुभकर्मण्य विघ्नमस्तु भवन्तो ब्रुवन्तु उत्तरे शुभकर्मण्य विघ्नमस्तु महागणपति प्रसादं शिरसा गृह्णामि सहस्रपरमा देवी श्रमोराधाङ्कुर सर्वगुंहरदेवां दूर्वादस्वप्ननाशिनी महागणपति प्रसाद सिद्धिरस्तु चक्षुषी नासिके श्रोत्रे हृदयमालभ्य दक्षिणोत्तरो पाणिं पादौ कृत्वा समृष्टौ ओम इति प्रतिपद्यते ओम पूर्वं संकल्पित सकलाभीष्टफलसिद्धिम् आन्ध्रराष्ट्रस्य प्रत्येकस्थायी सम्प्राप्त्यर्थम् आदित्यादिनमग्रह शान्तिहोमाक्षे कर्म करिष्ये यत्राग्निस्थाप्यते तत्र श्वेततन्दुरतो न्याया प्रादेशमात्रं चतुरस्रं वाभ्यां दर्भाभ्यां लक्ष्या प्राचेः पूर्वमदसं संदक्षिणारम्भमालिकेत् अथो नेचेः परसं स्तम्भश्चमारम्भमालिकेत् अवाकरोऽभ्युक्ष्या नैऋत्यान् देशे निरस्या अपवुपस्पृश्या